नरसिंहाय नमः। ॐ महासिंहाय नमः। ॐ दिव्यसिंहाय नमः। ॐ महाबलाय नमः। ॐ उग्रसिंहाय नमः। ॐ महादेवाय नमः। ॐ स्तम्भजाय नमः। ॐ उग्रलोचनाय नमः। ॐ रुद्राय नमः। ॐ सर्वभूताय नमः। ॐ श्रीमते नमः। ॐ योगानन्दाय नमः। ॐ त्रिविक्रमाय नमः। ॐ हराय नमः। ॐ कोलाहलाय नमः। ॐ चक्रिणे नमः। ॐ विजयिने नमः। ॐ जयवर्धनाय नमः। ॐ पञ्चननाय नमः। ॐ परमब्रह्मणे नमः। ॐ अघोराय नमः। ॐ घोरविक्रामाय नमः। ॐ ज्वालामुखाय नमः। ॐ ज्वालामालिने नमः। ॐ महाज्वालाय नमः। ॐ महाप्रभावे नमः। ॐ नितिलक्षाय नमः। ॐ सहक्षाय नमः। ॐ दुर्निक्षाय नमः। ॐ प्रतापनाय नमः। ॐ महाद्रंष्टौधाय नमः। ॐ प्रज्ञाय नमः। ॐ चण्डकोपिने नमः। ॐ सदाशिवाय नमः। ॐ हिरण्यकशिपुध्वंसिने नमः। ॐ दैत्यदानभञ्जनाय नमः। ॐ गुणभद्राय नमः। ॐ महाभद्राय नमः। ॐ बलभद्राय नमः। ॐ सुभद्रकाय नमः। ॐ करलाय नमः। ॐ विकरलाय नमः। ॐ विकर्त्रे नमः। ॐ सर्वकर्तिकाय नमः। ॐ शिंशिम्राय नमः। ॐ त्रिलोकात्माय नमः। ॐ ईशाय नमः। ॐ सर्वेश्वराय नमः। ॐ विभवे नमः। ॐ भैरवदम्भराय नमः। ॐ दिव्याय नमः। ॐ अच्युताय नमः। ॐ कविमाधवाय नमः। ॐ अधक्षजाय नमः। ॐ अक्षराय नमः। ॐ सर्वाय नमः। ॐ वनमालिने नमः। ॐ वरप्रदाय नमः। ॐ विशंभराय नमः। ॐ अद्भुताय नमः। ॐ भव्याय नमः। ॐ श्री विष्णवे नमः। ॐ पुरुषोत्तमाय नमः। ॐ अनघस्त्राय नमः। ॐ नखस्त्राय नमः। ॐ सूर्यज्योतिषे नमः। ॐ सुरेश्वराय नमः। ॐ सहस्रबाहुवाय नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वसिद्धिप्रदाकाय नमः। ॐ वज्रदंष्टाय नमः। ॐ वज्रनखाय नमः। ॐ महानन्दाय नमः। ॐ परन्तपाय नमः। ॐ सर्वमन्त्रिकृपाय नमः। ॐ सर्वयन्त्रविदारणाय नमः। ॐ सर्वतन्त्रात्माय नमः। ॐ अभक्ताय नमः। ॐ सुव्यक्ताय नमः। ॐ भक्तवत्सलाय नमः। ॐ वैशाखशुक्लभूतोत्थाय नमः। ॐ शरणागतवत्सलाय नमः। ॐ उदारकीर्ताय नमः। ॐ पुण्यात्माने नमः। ॐ महात्माने नमः। ॐ चण्डविक्रमाय नमः। ॐ वेदत्राय प्रपूज्याय नमः। ॐ भगवते नमः। ॐ परमेश्वराय नमः। ॐ श्रीवत्सङ्काय नमः। ॐ श्रीनिवासाय नमः। ॐ जगद्व्यापिने नमः। ॐ जगन्माय नमः। ॐ जगत्पालाय नमः। ॐ जगन्नाथाय नमः। ॐ महाकाय नमः। ॐ तिरुप्रभृते नमः। ॐ परमात्माय नमः। ॐ परम ज्योतिषे नमः। ॐ निर्गुणाय नमः। ॐ नृकेशरिणे नमः। ॐ परदत्ताय नमः। ॐ परधाम्ने नमः। ॐ सच्चिदानन्द विग्रहाय नमः। ॐ लक्ष्मीनृसिंहाय नमः। ॐ सर्वात्माने नमः। ॐ धीराय नमः। ॐ प्रहलादपालकाय नमः।